इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् पहलगाम आतंकी आक्रमणं भारतस्य नारीशक्तीनां कृते समाह्वानम् आसीत्। सममेव आक्रमणस्य व्यूहरचयितॄणां कृते मृत्योः सन्देशमेव वर्तते। प्रधानमन्त्रिणा उक्तं यत् तस्य प्रशासनं महिला नेतृत्वे विकासं शासनस्य मुख्यबिन्दुरूपेण निर्माति। कोलम्बिया देशेन आधिकारिकतया स्वस्य वक्तव्यं प्रत्यावर्तितं यत् सिन्दूराभियानावधौ भारतीयप्रहारेण पाकिस्ताने प्राणहानिविषये शोकसंवेदना प्रकटितम् आसीत्। विदेशसचिवः विक्रम मिस्री इत्यनेन वाशिंग्टन नगरस्य यात्रावधौ अमेरिकीय प्रशासनस्य वरिष्ठाधिकारिभिः सह उच्चस्तरीयोपवेशनं कृतम्। अपि च फ्रेंच ओपन पुरुषयुगलक्रीडायाम् अद्य पेरिस नगरे भारतस्य यूकी भाम्री तस्य अमेरिकीय सहभागी रॉबर्ट गैलोवे च निकोला मैक्टिक माइकल वीनस इत्युभौ पराजित्य तृतीयपरिक्रमे प्रविष्टवन्तौ। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य भोपालस्य जम्बूरी प्राङ्गणे लोकमाता देवी अहिल्याबाई इत्यस्याः 63तम्याः जयन्त्याः अवसरे आयोजिते महिला सशक्तीकरण सम्मेलनं सम्बोधितवान्। अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् पहलगाम आतंकी आक्रमणं भारतस्य नारीशक्तीनां कृते समाह्वानम् आसीत्। सममेव आक्रमणस्य व्यूहरचयितॄणां कृते मृत्योः सन्देशमेव वर्तते। असौ प्रोक्तवान् यत् भारतं कश्चिदपि परोक्षयुद्धम् अक्षम्यरूपेण द्रक्ष्यति। पहलगाम में आतंकियों ने सिर्फ भारतीयों का खून ही नहीं बहाया, हमारी संस्कृति पर भी प्रहार किया है। आतंकवादियों ने भारत की नारी शक्ति को चुनौती दी है। ये चुनौती आतंकवादियों और उनके आकाओं के लिए काल बन गई है। काल। ऑपरेशन सिंदूर आतंकवादियों के खिलाफ भारत के इतिहास का सबसे बड़ा और सफल ऑपरेशन है। प्रशासनस्य जनकल्याणयोजनानाम् उल्लेखयता सः अवदत् यत् अस्माकं प्रशासनं लोकमाता अहिल्याबाई देव्याः नागरिकदेवो भव इति मन्त्रमालक्ष्य कार्यं करोति। अस्माकं प्रशासनं महिला नेतृत्वे विकासस्य दृष्टिकोणं मुख्याधारत्वेन निर्माति। प्रशासनस्य प्रत्येक महत् योजनासु महिलानां महत्वपूर्णिका भूमिका अस्ति। नागरिक देवो भव गवर्नेंस का मंत्र है। हमारी सरकार विमेन लेड डेवलपमेंट के विजन को विकास की धुरी बना रही है। सरकार के हर बड़ी योजना के केंद्र में माताएं, बहनें, बेटियां हैं। गरीबों के लिए 4 करोड़ घर बनाए जा चुके हैं और इनमें से अधिकतर घर हमारी माताओं बहनों के नाम पर है। इनमें से ज्यादातर महिलाएं ऐसी हैं जिनके नाम पहली बार कोई संपत्ति दर्ज हुई है। अस्मिन् कार्यक्रमे श्रीमोदिना 60 कोटिरूप्यकाणां व्ययेन 24,101 परिमितेषु नवनिर्मितस्य दतिया विमानस्थानकस्य प्रायः 37 कोटिरूप्यकाणां व्ययेन नवनिर्मितस्य सतना विमानस्थानकस्य च उद्घाटनं कृतम्। सः इन्दौरनगरे मेट्रो रेलयानस्य प्रथमचरणस्य उद्घाटनमपि अकरोत्। तेन 1,70,200 अटलग्राम सेवासदनस्य निर्माणार्थं प्रथमदेयमूल्यस्य अपि विमोचनं कृतम्। अटलग्राम सुशासन भवनानां निर्माणेन ग्रामपञ्चायतानां स्थायी भवनस्य सुविधा प्रदानं भविष्यति। कोलम्बिया देशेन आधिकारिकतया स्वस्य वक्तव्यं प्रत्यावर्तितं यत् सिन्दूराभियानावधौ भारतीयप्रहारेण पाकिस्ताने प्राणहानिविषये शोकसंवेदना प्रकटितमासीत्। एतद्वक्तव्यं कांग्रेसदलस्य सांसद शशि थरूरस्य नेतृत्वे सर्वदलीयप्रतिनिधिमण्डलस्य कोलम्बिया देशस्य विदेश उपमन्त्री रोजा योलाण्डा विसेन्तो इत्यनेन सह मेलनानन्तरम् आगच्छत्। कोलम्बिया देशस्य मन्त्रिभ्यः वरिष्ठाधिकारिभ्यः च ज्ञापयन् कांग्रेसदलस्य सांसद शशि थरूरस्य नेतृत्वे बहुदलीयप्रतिनिधिमण्डलेन घटनायाः विषये भारतस्य दृष्टिकोणं प्रकटितम्। कोलम्बिया देशस्य वक्तव्ये निराशा च प्रकटिता। The President is quite correct. We value very much the connection with BRICS, of which we are a founding member. We are also very, very attached to the growth of the global south, the countries of the developing world. And as far as India, which recently chaired the global south, is concerned, we would love to march together on the adventure of development and progress. तत्रैव शिवसेना सांसद श्रीकान्त एकनाथ सिन्धे इत्यस्य नेतृत्वे प्रतिनिधिमण्डलस्य सियरा लियोन देशस्य यात्रायाः समापनम् अभवत्।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतीय स्टेट बैंक इत्यस्यानुसारं वित्तीयवर्षे 2023-2024 वर्षे भारतस्य सकलगृहोत्पादः 6.5% भवितुमर्हति, यस्मिन् चतुर्थे त्रैमासिके 7.4% वृद्धेः समर्थनं प्राप्तमस्ति। इमां वृद्धिं त्रैमासिकावधौ वित्तीयनिवेशे 9.4% वृद्ध्याः सहायता प्राप्ता। अस्मिन् वर्षे वित्तीयनिर्माणे 7.1% वृद्धिः सञ्जाता। विदेशसचिवः विक्रममिस्री इत्यनेन वाशिंग्टन नगरस्य यात्रावधौ अमेरिकीय प्रशासनस्य वरिष्ठाधिकारिभिः सह उच्चस्तरीयोपवेशनं कृतं। स्वभ्रमणावधौ विदेशसचिवः श्रीमिस्री अमेरिकी विदेशसचिवेन क्रिस्टोफर लैंडो इत्यनेन सह मिलितवान्, यस्मिन् उभौ पक्षौ द्विपक्षीय कार्यक्रमाणां समीक्षितवन्तौ। उभौ बलं प्रदत्तवन्तौ यत् प्रौद्योगिकी व्यापारः प्रतिभाज 21तमे शतके भारतामेरिका सहभागिता निर्माणस्य प्रमुखाः स्तम्भाः भविष्यन्ति। कोषस्य उपसचिवः माइकल फॉलकेंडर इत्यनेन सह विदेशसचिवः आर्थिकवित्तीयसम्बन्धानां दृढीकरणस्य उपायानां विषये चर्चां कृतवान्, यत्र अन्ताराष्ट्रियवित्तीयसंस्थासु सहकार्यम् आगामिषु वित्तीयकार्याणि कार्यदलप्रक्रियासु समन्वयः चास्ति। सः अमेरिके वाणिज्यस्य उपसचिवः जेफ्री केस्लर इत्यनेन सह भारतामेरिका द्विपक्षीय व्यापारप्रगतेः समीक्षां कृतवान्। सः उद्योगप्रतिनिधिभिः सह महत्वपूर्णेषु उदयमानेषु च प्रौद्योगिकीषु द्विपक्षीय सहकार्यम् इतोपि सुदृढं कर्तुम् उपवेशनं कृतवान्। मिजोरम राज्ये लौङ्गटेले नगरे प्रचण्डवृष्ट्या कारणेन भूस्खलनस्यानन्तरं वसतिगृहं समेत 6 गृहाणां पतनेन अनेके जनाः मृताः इत्याशङ्का वर्तते। अधिकारिणः प्रोक्तवन्तः यत् शुक्रवासरे रात्रौ प्रायः 10:30 बाजारवेङ्ग चान्दमारी क्षेत्रयोः एषा घटना अभवत्। राज्यापत्प्रतिक्रियाबलस्य इत्येतस्य नेतृत्वे तृतीय भारतीय आरक्षित बटालियन इत्यस्य च कर्मचारिभिः मण्डलस्य बृहत्तमस्य नागरिकसमाजसमूहस्य यंग लाई एसोसिएशन इत्यस्य स्वयंसेवकानां साहाय्येन उद्धारकार्यक्रमाः प्रचलन्ति। अधुनापि अधिकविवरणं प्रतीक्षते। फिट इंडिया संडे ऑन साइकिल इति पदसञ्चलनस्य 25तमं संस्करणं श्वः सम्पूर्णे देशे एकविशेषत्रिरङ्ग जनसभारूपेण आमानयिष्यते। केन्द्रीय युवप्रकरक्रीडामन्त्री डॉ मनसुख माण्डवीय राष्ट्रिय राजधान्यां नवदिल्ल्याम् अस्य विशेषसंस्करणस्य नेतृत्वं करिष्यति। अस्मिन् कार्यक्रमे ओलम्पिक पदक विजेता योगेश्वर दत्तः, अन्ताराष्ट्रिय मल्लयुद्धक्रीडिका सरिता मोरः, चलच्चित्र अभिनेता शार्वरी, पूर्व क्रिकेट क्रीडकः चयनकर्ता च सबा करीमः चेत्येनं समेत्य अन्ये गणमान्यजनाः भागग्रहणं करिष्यन्ति। महाराष्ट्रस्य राज्यपालः CP राधाकृष्णन् अद्य मुम्बईनगरस्थे राजभवने अहिल्यादेवी होल्कर इत्यस्याः 63म्याः जयन्त्यावसरे तस्यै पुष्पाञ्जलिं समार्पयत्। मुख्यमन्त्री देवेन्द्र फडणवीसः अपि नागपुरे तां प्रति श्रद्धापुष्पाञ्जलिम् अयच्छत्। लोकमाता देवी अहिल्याबाई होल्करा मराठा साम्राज्यस्य शक्तिशालिनी प्रभावशालिनी च शासिका आसीत्। जम्मूकश्मीरे भारतीय रेल मन्त्रालयः बागवानी विभाग इत्यनयोः तत्त्वावधाने अद्य कटरा रेलस्थानकात् मुम्बई रेलस्थानकं यावत् चेरी कार्गो इत्यस्य प्रथम यातायात सौविध्यस्य आरम्भो जातः। अस्माकं वार्ताहरेण प्रतिपादितं यत् एतत् जम्मूकश्मीरस्य बागवानी क्षेत्रं संवर्धयितुं प्रमुखे आपणैः सह सम्पर्कं संवर्धयितुं च एको महत्वपूर्णपदक्षेपो वर्तते। अस्य पदक्षेपस्य उद्देश्यं स्थानीय बागवानी क्षेत्रम् एकं विश्वसनीयं कुशलं संसाधनप्रदानं कृत्वा तेषां समर्थनम् अस्ति। फ्रेंच ओपन पुरुषयुगल क्रीडायाम् अद्य पेरिस नगरे भारतस्य युकी भाम्रे तस्य अमेरिकीय सहभागी रॉबर्ट गैलोवे च निकोला मैक्टिक माइकल वीनस इत्युभौ पराजित्य तृतीय परिक्रमे प्रविष्टवान्। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् पहलगाम आतंकी आक्रमणं भारतस्य नारीशक्तीनां कृते समाह्वानम् आसीत्। सममेव आक्रमणस्य व्यूहरचयित्रीणां कृते मृत्योः सन्देशम् एव वर्तते। प्रधानमन्त्रिणा उक्तं यत् तस्य प्रशासनं महिलानेतृत्वे विकासं शासनस्य मुख्यबिन्दुरूपेण निर्माति। अपि च विदेशसचिवः विक्रममिस्री इत्यनेन वाशिंग्टन नगरस्य यात्रावधौ अमेरिकीय प्रशासनस्य वरिष्ठाधिकारिभिः सह उच्चस्तरीयोपवेशनं कृतम्।